We can't hear you, Bhagini. Yeah, now? Yes. Sorry. नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इको एणचि एचो यवायावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आतश्च उपसर्गादृतिधातौ वासुप्यापि शलेः औतोंशसोः एङि पररूपम् ओमाङोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडिते डाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च Again, we're not able to hear, Bhagini. ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हसि च। Still not able to hear. Hello. Can you hear? Hari Om. Yes. Was there a break? I mean, I didn't hear any break as such. Can you hear now, Rama Bhagini? I think others are able to hear. Okay. Maybe there was some connectivity issue, but should be fine. Now you're fine. Yeah. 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 Okay. I don't know. Okay. So, अच्सन्धिप्रकरणे गुणसन्धिः वृद्धिसन्धिः इति सन्धिद्वयम् अस्माभिः अधीयमानमस्ति। वृद्धिसन्धेः अन्तिमं सूत्रम् अद्य पठामः। अनेनैव क्रमेण गच्छामः चेत् इको एणचि इकः स्थाने यण् स्यादचि संहितायां विषये इति यण् सन्धिविधायकं सूत्रम्। एचोयवायावः वान्तो यि प्रत्यये इति अयादि सन्धिविधायकं सूत्रद्वयम्। ततः कानिचन सूत्राणि अपि अयादिसन्धिविधायकानि। एकः पूर्वपरयोः इति अधिकारः ततः परम् आरभ्यते। पूर्वपरयोः एकादेशः विधीयते। अन्तादिवच्च षट्वतुकोरसिद्धः इति एकादेशविषये सामान्यनियमः। तेषां विषये अग्रे कदाचित् जानीमः। तत्र कोऽपि सन्धिः न विधीयते। किमपि कार्यं नास्ति, कोऽपि सन्धिः नास्ति। एषः एकादेशः कीदृशः भवति? सः अन्तादिवद् भवति। षत्वतुकोर्विषये असिद्धश्च भवति इति एताभ्यां सूत्राभ्याम् उच्यते। वस्तुतः सन्धिविधानं तु आद्गुणः इत्यतः आरभ्यते। आत् अचि गुणः, अवर्णादचि परे गुणः पूर्वपरयोः एकादेशः भवति इति सूत्रार्थः। गुणो नाम कः? अदेङ्गुणः इति संज्ञासूत्रेण ह्रस्व अकारः दीर्घौ एकार ओकारौ च गुणसंज्ञकौ भवतः। आत् अचि परे तत्र अवर्णात् इकारे परे एकारः, उकारे परे ओकारः, ऋ लृ एतयोः परयोः अर् अल् इति रपरः लपरो वा अकारः भवति पुरण्रपरः इत्यनेन इति गुणसन्धेः नियमः। गुणसन्धेः अपवादः अस्ति वृद्धिरेचि। आत् एचि परे वृद्धिः। अवर्णाद् ए ऐ एतयोः परयोः ऐकारः, ओ औ एतयोः परयोः औकारः आदेशः भवति वृद्धिरेचि इत्यनेन। तत्र वृद्धिरादैच् इति संज्ञासूत्रमस्ति। आ ऐ औ एते त्रयः वर्णाः वृद्धिसंज्ञकाः भवन्ति। ते वर्णाः एव अत्र आदेशत्वेन विधीयन्ते।
अपरमपि सूत्रम् अधीतं वृद्धिसन्धेः एत्येधत्यूट्सु इति। एति एधति ऊट्। एति इति इण् धातोः रूपम्, एधति इति एध धातुः तस्य रूपाणि, एवम् ऊट् इति व्याकरणे कश्चित् आदेशः। एतेषु परेषु वृद्धिः भवति। तत्र एति एधति एतयोः विषये अग्रे एङि पररूपम् इति पररूपसन्धिः प्राप्नोति। यत्र उपसर्गः धातुः अस्ति तत्र पररूपं प्राप्नोति, तद् बाधित्वा अनेन वृद्धिः विधीयते। ऊट् इत्यत्र तु अ प्लस् उ गुणं बाधित्वा वृद्धिः भवति इति ज्ञातवन्तः। अग्रे कानिचन वार्तिकानि अपि अस्माभिः अधीतानि अत्र वृद्धिविषये। सामान्यतः वृद्धिविधायकानि, यथा एत्येधत्यूट्सु इत्यत्र पररूपस्य गुणस्य च अपवादत्वेन वृद्धिः विधीयते। एवमेव कानिचन वार्तिकानि सन्ति यैः वृद्धिः विधीयते। अक्षादूहिन्याम् उपसङ्ख्यानम् इत्यनेन अक्षशब्दाद् ऊहिनी शब्दे परे वृद्धिः भवति। अक्षौहिणी इति शब्दः सिद्ध्यति। प्रादुहोढोढ्यशैष्येषु इत्यनेन प्र इत्यस्मात् ऊह ऊढ ऊढि एष एष्य एतेषु पञ्चसु शब्देषु परेषु वृद्धिः भवति। प्रौहः प्रौढः प्रौढिः प्रैषः प्रैष्यः इति पञ्चपदानि सिद्ध्यन्ति। ऋते च तृतीया समासे, तृतीया तत्पुरुषसमासे यत्र पूर्वपदम् अकारान्तं भवति, उत्तरपदं च ऋत इति भवति। ऋत नाम गता इत्यर्थः। सो सुखेन ऋतः सुखार्तः, दुःखेन ऋतः दुःखार्तः, कष्टेन ऋतः कष्टार्तः इति गुणस्य अपवादत्वेन तत्रापि वृद्धिः भवति। सा च वृद्धिः आकारः उरण्रपरः इत्यनेन रपरः भवति। अतः आर् इति आदेशः भवति। चतुर्थं च वार्तिकमासीत् प्रवत्सतर कम्बल वसन ऋण दशानां ऋणे, ऋणशब्दे परे एते षट् शब्दाः सन्ति। प्र ऋणं प्रार्णं, वत्सतर ऋणं वत्सतरार्णं, कम्बलार्णं वसनार्णं ऋणार्णं दशार्णः दशार्णा इत्येते शब्दाः सिद्ध्यन्ति. So these are vartikas with limited application. So there are certain words which the vartikakara is trying to bring into the fold of Paninian system, because by normal rules they will qualify for something else, whereas in usage they are found to be used with vriddhi. So he is bringing them into the fold. Okay. So agre vriddheः एकं सूत्रम् अस्ति आटश्च इति. वस्तुतः इदं सूत्रं लघुसिद्धान्तकौमुद्यां नास्ति। अग्रिमम् उपसर्गादृतिधातौ इति सूत्रमेव अस्ति। तथापि प्रायः अवगम्यते इत्यतः संक्षेपेण वदामि। आटः च तत्र अडागमः आडागमः इति भवति। अट् तथा आट् इति सामान्यः विषयः इत्युक्ते प्रायः अन्यत्रापि उपयोगाय स्यात् इत्यतः वदामि। अट् आट् इति लङ् लकारे धातुभ्यः धातोः आदौ अकारः विधीयते किल, स एव अडागमः इत्युच्यते। यथा पठति इत्यत्र अपठत्, लिखति अलिखत्, चोरयति अचोरयत्, नृत्यति अनृत्यत्। सो तत्र अकारस्य आगमः भवति। नूतनतया यः अकारः नासीत् सः अकारः तत्र योज्यते धातोः, अतः अडागमः इत्युच्यते। अट् इति टकारस्य तत्र इत्संज्ञा भवति, हलन्त्यमिति लोपः। अकारः आगमः भवति धातोः। तत्र विशेषः आट् अजादीनां हलादि धातुः अस्ति चेत् अ इत्यस्य योजनं भवति। अपठत् अलिखत् अवर्धत इत्यादि। यत्र तु अजादि धातुः अस्ति तत्र आट् इति आगमः। Instead of a, we add a as the agama.
किमर्थम् इति चेत् एतदर्थम्। यदि अजादिधातुः अस्ति यथा ईक्षते इति धातुः अस्ति, ऊहते, ऊहति, ऊहते पदं न स्मरामि, ऊहति इति धातुः अस्ति, अथवा ऋच्छति इति धातुः अस्ति। एते सर्वे धातवः अजादिधातवः, एधते। सो यदि अजादिधातुः अस्ति तर्हि अकारः न भवति अपितु आकारः भवति इत्युच्यते। आ ईक्षते, आ ऊहति, आ ऋच्छति, आ एधते इत्यादि आट् आगमः भवति। ते इति तु नास्ति, तत्र ऐक्षत, औहत् इत्यादि। ईक्ष इत्यस्ति चेत् आ ईक्ष, आ ऊह, आ ऋच्छ, आ एध। तदानीम् अनेन किमुच्यते? आटः, आटः इति पञ्चमी, अचि इति अनुवर्तते, इको एणचि इत्यतः अचि इति अनुवर्तते। आटः अचिपरे वृद्धिः भवति। इदानीं सूत्राणां सामान्यज्ञानमस्ति इत्यतः अवगन्तुं बहु सुलभं भवति। आटः अचि वृद्धिः, यदा एषः आट् अस्ति ततः कोऽपि अज्वर्णः अस्ति तर्हि वृद्धिः भवति। सो अत एव आ ईक्ष इत्यत्र ऐक्षत। बहुभिः एषः प्रश्नः पृष्टः अस्ति। अपठत् इतिवत् अईक्ष चेत् तत्र किं भवेत्? गुणः भवति चेत् एक्ष इति भवेत्। कथम् ऐक्ष इति बहुभिः तदा तदा पृच्छ्यते। सर्वत्र अकारस्य योजनं चेत् किमर्थं तत्र भेदः? अत्र भेदः वस्तुतः पाणिनिः कथं करोति? आकारं योजयति, विशिष्य आट् इति। तस्य आटः अचिपरे पूर्वपरयोः वृद्धिः भवति। अतः आ ईक्ष इत्यत्र ऐक्षत, आ ऊह औहत्, आ ऋच्छति आर्च्छत्, आ एधते ऐधते। सो ऐ औ आर् इति वृद्धिवर्णः तत्र आदेशः भवति। तदर्थम् इदं सूत्रमस्ति आटश्च, आटः अचिपरे वृद्धिः भवति। इदानीं तु लघुकौमुद्याम् इदं सूत्रं न स्वीक्रियते। किमर्थम्? अस्माभिः इदानीं धातुरूपाणि विशिष्य न अधीयन्ते। एतत्तु कुत्र भवति? केवलम् एवं धातूनां लङ्लकारस्य रूपं कथम् इति ज्ञानवेलायामेव अस्य उपयोगः भवति। भिन्नं भिन्नं पदम् अस्ति चेत् तत्र उदाहरणं न भवति। तदर्थं लघुकौमुद्याम् इदानीं न दीयते। तिङन्तप्रक्रियायां यत्र अपेक्ष्यते तत्र इदं सूत्रं भवति, किन्तु ज्ञातुं सरलम्। अहं किं वक्तुमिच्छामि? लघुसिद्धान्तकौमुदी इति पाणिनीयप्रवेशाय ग्रन्थः, किन्तु अत्र सर्वाणि सूत्राणि न सन्ति चेदपि सूत्रं कुत्र अस्ति, तत्र अनुवृत्तिः किमस्ति इति दृष्ट्वा नूतनसूत्राणामपि अर्थं ज्ञातुम् अस्मासु सामर्थ्यम् उत्पद्यते. So as we study Vyakarana, so you don't need to expect that every sutra needs to be taught. So if you find a new sutra, you can find out where it is. You can see what comes before. You can check out the Anuvritti and see if you are able to at least roughly understand the sutra. That is how we can proceed. If you want me to teach all the 4,000 sutras, it will not happen in this lifetime. Okay, it's a journey of a lifetime, but not necessarily that everything will be taught. गुरोः ज्ञानं प्राप्तव्यं, तेन सह स्वाध्यायः अपि सम्यक् मार्गेण करणीयः। केवलं पठित्वा अहं जानामि इत्यपि न भवति, केवलं श्रुत्वा प्राप्नोमि ज्ञानम् इत्यपि न भवति। उभयं मिलित्वा यदा गच्छति तदा एव शास्त्रे प्रगतिः साधयितुं शक्यते. Right? So
ओके ऊहते इति आत्मनेपदी सत्यं तत्र मम स्मरणे नासीत् सो इफ् इट् इस् ऊहते औहत इति लङ्लकारे रूपं भवति अत्र कश्चित् प्रश्नः आसीत् अत्र अत् किल अट् इति किम् अत् इति भिन्नम् अट् इति भिन्नम् अत् अदेङ्गुणः इत्यत्र अत् इति यदि यद्दृष्टं तत्तु ह्रस्व अकारः इत्यर्थः सः भिन्नः अट् इति आगमः यत्र अस्ति सः भिन्नः आगमानां विषये वयं यदा हल् सन्धीन् प्रविशामः तत्र पश्यामः सो अट् इति आगमः सो द ट देयर हैज अ स्पेसिफिक पर्पस तित् इति उच्यते यत्र टकारः इत्संज्ञां प्राप्नोति अट् आट् नुट् इत्यादि बहुत्र व्याकरणे आगमानां टकारः इत्वर्णत्वेन योज्यते ट ट ट इति तस्य प्रयोजनमपि अस्ति तद् अग्रे पश्यामः सो अत् अट् इति भिन्नं सर्वथा भिन्नं द मीनिंग इज टोटली डिफरेंट ओके इदानीम् अग्रे गच्छामः एवञ्च वृद्धिरेचि एत्येधत्युट्सु आटश्च इति सूत्रत्रयं वृद्धिविधायकं चतुर्थमस्ति उपसर्गा धृतिधातोः धातौ इति तस्य विषये अद्य वयं पश्यामः सो अद्यतनवर्गे उपसर्गा धृति धातौ इति सूत्रं किन्तु तत्र संज्ञाद्वयम् उपयुज्यते उपसर्गः इति काचित् संज्ञा धातुः इत्यपि काचित् संज्ञा तर्हि उपसर्गः नाम कः धातुः नाम कः इति अस्माभिः ज्ञातव्यम् तत्र उपसर्गसंज्ञा विधायकं सूत्रमस्ति उपसर्गाः क्रियायोगे प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः इति सूत्रार्थः उच्यते तत्र इदं संज्ञासूत्रं प्रथमाध्याये चतुर्थपादे अस्ति पूर्वतनं सूत्रं पश्यामः चेत् प्रादयः इति अस्ति ततोपि पूर्वं गच्छामः चेत् निपाताः इत्यस्ति वस्तुतः अत्र निपाताः इति अधिकारः अस्ति निपाताधिकारे प्रादयः उपसर्गाः क्रियायोगे उपसर्गसंज्ञा विधीयते प्रादयः तत्र सूत्रार्थः दत्तः अस्ति प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः प्रादयः नाम के प्र आदिः येषां ते प्रादयः प्र इति आरभ्य ये सन्ति ते प्रादयः के इति आवलिः अपि तत्रैव दीयते प्र परा अप सम् अनु अव निस् निर् दुस् दुर् वि आङ् नि अधि अपि अति सु उत् अभि प्रति परि उप एते प्रादयः 22 शब्दाः सन्ति प्रादयः प्र इत्यादयः एतेषाम् उपसर्गः इति संज्ञा भवति कदा भवति क्रियायोगे यदा क्रियया सह योगः सम्बन्धः भवति यथा आगच्छति सो गच्छति गमनक्रिया अस्ति क्रियया सह यदा आ इति कुत्र अस्ति एतत् पश्यामः चेत् अत्र आङ् इत्यस्ति वस्तुतः आङ् इत्यत्र ङकारस्य इत् संज्ञा भवति हलन्त्यं किमुक्तम् उपदेशे अन्त्यं हल् उपदेशः नाम कः धातु सूत्र गण गणपाठः इति एकं दृष्टवन्तः यदि न स्मरन्ति बहुकालः अभूत् आदौ पीठिकासु गणपाठः नाम कः पाणिनिः तत्र तत्र
शब्दानाम् एकं गणं करोति। यथा प्रादयः इत्युक्ते तेन कश्चित् गणः कृतः। एतेषां 22 शब्दरूपाणाम् एकः गणः, तस्य गणस्य नाम प्रादिः। तस्मिन् गणे एते सर्वे सन्ति। तत्र यत्र अपेक्ष्यते आङ् इत्यत्र ङकारस्य इत् संज्ञा अस्ति हलन्त्यम् इत्यनेन तस्य उपयोगः अपि अस्ति। So there is only a and there is आङ्। अत्र सर्वत्रापि इत् संज्ञा भवति इति न। सम् इत्यत्र मकारस्य इत् संज्ञा नास्ति, निस् निर् इत्यादिषु नास्ति। इत् संज्ञा विषये एकं स्मर्तव्यं, प्रयोजनम् आश्रित्य। यत्र प्रयोजनम् अस्ति तत्रैव इत् संज्ञा भवति। अत्र आङ् इत्यत्र ङकारस्य इत् संज्ञा अस्ति, अतः आ इति भवति। क्रियया योगे, यत्र क्रियायोगः अस्ति तत्र उपसर्ग संज्ञा भवति। So a is called an उपसर्ग when associated with क्रिया। अयम् अंशः प्रायः अत्रैव ज्ञायते। सामान्यतः वयं किं चिन्तयामः, प्र पर इत्यादि सर्वेपि उपसर्गाः इत्येव वयं सर्वे चिन्तयामः, किन्तु एते सर्वदा उपसर्गाः न। They are not always उपसर्गास्। क्रियायोगे यत्र क्रियायोगः अस्ति तत्रैव उपसर्गः इति संज्ञा भवति। यत्र तु क्रियया सह सम्बन्धः नास्ति। प्रसिद्धम् अन्यदेकम् उदाहरणम् अस्ति, आ हिमालयाद् भारतम्। तत्र मर्यादा अभिविधिः इत्यस्ति। To show the extent or the limit, we use the word called a. So a Himalayad Bharatam means India extends till and including the Himalayas ityarthah. So atra a Himalayad Bharatam ityatrapi a ityasti, agachati ityatrapi a, ubhayamapi atra asti। किन्तु यत्र क्रियायोगः अस्ति तत्रैव उपसर्ग संज्ञा भवति। यत्र तु क्रियायोगः नास्ति, there is no kriya here. It is just saying till Himalayas, India extends till the Himalayas. So here there is no kriya, there is no direct association with kriya, and therefore this is not an upasarga. उपसर्ग इति व्याकरणे बहु विशिष्टा संज्ञा अस्ति। यत्र क्रियायोगः अर्थात् धातुना सह सम्बन्धः यत्र अस्ति तत्रैव उपसर्ग संज्ञा भवति, अन्यत्र उपसर्ग संज्ञा न भवति। तस्य प्रयोगः कर्तुं शक्यते। सो प्रादयः इत्यनेन तत् अव्ययं भवति, एवमपि उपयोगः कर्तुं शक्यते। सो किन्तु उपसर्ग संज्ञा न भवति। उपसर्ग संज्ञा न भवति चेत् उपसर्ग निमित्तानि कार्याणि न भवन्ति। व्याकरणे बहुत्र उपसर्गाणां विशिष्य यत्किमपि कार्यम् उच्यते चेत् यत्र क्रियायोगः तत्रैव भवति, अन्यत्र उपसर्ग संज्ञा न भवति। सत्यम् आबाल गोप विदिता इत्यत्र आ इति अस्मिन्नेव अर्थे इत्यस्ति। आबालम् आगोपम्। So even to children, even to gopas, she who is known इत्यर्थे बहुत्र एवम् आ इत्यस्य प्रयोगः भवति, तत्र उपसर्गः नास्ति। कश्चित् प्रश्नः, गणपाठे कः क्रमः, अकारादिक्रमः वा इति। गणपाठे सामान्यतः तथा कोऽपि क्रमः नास्ति। यथा पाणिनिना दीयते गणपाठः, तत्र केवलं शब्दानाम् आवलिः। मोस्ट्ली तत्र एवं क्रमः अकारादिक्रमः वा कश्चित् विशिष्टः क्रमः वा न भवति। अस्तु, एवञ्च उपसर्गः नाम कः? एते एव, there are only 22, there are no more. So एते एव उपसर्गसंज्ञकाः भवन्ति।
कदा क्रियायोगे एवञ्च उपसर्गः नाम कः इति ज्ञातम् सो प्र परा अपसम् इत्यादयः उपसर्गाः तर्हि धातुः नाम कः इति अग्रिमः प्रश्नः धातुसंज्ञा विधायकं सूत्रमस्ति भूवादयो धातवः इति प्रथमाध्यायस्य तृतीयपादे प्रथमम् इदं सूत्रं भूवादयो धातवः क्रियावाचिनः भ्वादयः धातुसंज्ञाः स्युः इति सूत्रार्थः भ्वादयः भू इत्यारभ्य ये शब्दाः पठ्यन्ते ते सर्वे धातुसंज्ञाः भवन्ति कदा क्रियावाचिनः क्रियारूपम् अर्थं यत्र बोधयन्ति इदं संज्ञासूत्रमस्ति धातुसंज्ञां बोधयति भू वा आदयः धातवः उभयमपि प्रथमाविभक्तौ बहुवचने अस्ति भूसत्तायाम् इति प्रथमः धातुः यथा प्र इति आरभ्य यदुच्यते ते प्रादयः एवं भू इत्यारभ्य यदुच्यते ते भ्वादयः इत्युच्यते तत्र पश्यामः चेत् प्रथमः धातुः अत्र धातुपाठः इति पश्यामः चेत् सो प्रथमः अस्ति भू भू येध स्पर्ध गाध इत्येवं धातवः सन्ति एते सर्वे अपि धातुसंज्ञाः भवन्ति प्रायः 2,000 धातवः पाणिनिना पठिताः सन्ति धातुपाठे तत्र क्रियावाचिनः इत्युच्यते कः अर्थः इति चेत् तस्य उदाहरणार्थमेव अत्र वा इत्यपि पाणिनिना योजितमस्ति वा इति द्वेधा उपयुज्यते वा गतिगन्धनयोः इति धातुः अस्ति वाति नाम गच्छति that which is constantly moving is वायुः so वाति गच्छति इत्यर्थः अपि भवति सुगन्धं वहति इत्यपि अर्थः भवति वायुः वाति इति यदा क्रियावाचकत्वम् अस्ति so when this indicates an action then this va is a dhatu किन्तु यदा रामः कृष्णः वा आगच्छेत् so अत्र वा इत्यस्य विकल्पार्थकत्वम् और राम और कृष्णमेकम् so अत्र क्रियावाचकत्वं नास्ति यद्यपि वा इति धातुपाठे अस्ति यत्र क्रियावाचकत्वम् अस्ति when it represents some kind of an action then it is a dhatu when it represents some meaning which is not an action like va there is a vikalpa then it is not a dhatu so kriyavachinah bhwadayah bhwadi gane pathitaah shabdaah bhwadi can mean only the first gana right bhwadi ganah adadi ganah juhotyadi ganah ityadi dasha ganah santi dhatushu tatra prathamah bhwadihi but the entire dhatu patha can also be represented as bhwadi यतोहि सम्पूर्णस्य धातुपाठस्य प्रथमः धातुः भू इत्येव अतः एते सर्वेपि प्रायः 2,000 शब्दाः यदा क्रियावाचिनः भवन्ति तदा धातुसंज्ञाः भवन्ति इति धातुसंज्ञा अनेन योगे प्रादीनाम् उपसर्गसंज्ञा भवति so we have upasarga and we have dhatu उपसर्गाः क्रियायोगे इति उपसर्गसंज्ञा विधायकं सूत्रं भूवादयो धातवः इति धातुसंज्ञा विधायकं सूत्रम् ओके इदानीं संधि सूत्रमस्ति उपसर्गाद् ऋति धातौ इति सो अवर्णान्ताद् उपसर्गात् ऋकारादौ धातौ परे वृद्धिः एकादेशः स्यात् इति
सूत्रार्थः. सो अवर्णान्तात् उपसर्गात् ऋकारादौ धातौ परे. सो संहितायाम् आद्गुणः वृद्धिरेचि आत् इति अनुवर्तते, वृद्धिः इति अनुवर्तते. वृद्ध्यादेश विधायकं सूत्रम्. सो उपसर्गाद् ऋति धातौ आत् वृद्धिः. संहिताधिकारः अस्ति, एकः पूर्वपरयोः इत्यपि अधिकारः अस्ति. सो संहितायाम् आत् उपसर्गात् ऋति धातौ पूर्वपरयोः एका वृद्धिः आदेशः स्यात्. सो आत् उपसर्गात् इति द्वयमपि पंचमी विभक्तौ अस्ति. ऋति धातौ इति उभयमपि सप्तमी विभक्तौ अस्ति. एकः इति एका वृद्धिः. सो इफ यू मेक इट विशेषण टु वृद्धि, इट इज जस्ट द लिंग बेस्ड ऑन एकः गुणः एका वृद्धिः. कः अर्थः? आत् उपसर्गात् इति पंचमी, ऋति धातौ इति सप्तमी, पूर्वपरयोः वृद्धिः भवति. वृद्धिः इति प्रथमा. आत् उपसर्गात् avarnantad upasargat. So at is the same adgunaha that we are getting, which is akara in panchami. So here, since it is qualifying upasarga, an upasarga ending in akara, it can be hrasva, can be dirgha. So pra, para, apa, ava ityadi avarnantaha upasargaha riti dhatau. Tatra dhatau iti visheshyam, riti iti visheshanam, rikaradau dhatau. So a dhatu beginning with rikara. When I say dhatu, it is always a dhatu rupa. Kevalasya dhatoho prayogaha na bhavati. Ataha kridantam va tingantam va dhatoho kaschit pratyayaha bhavatyeva. It can be kridanta, it can be tinganta. It is still a dhatu. I mean, upasarga is immediately before the dhatu. Upasargasya sakshat dhatuna saha sambandhaha bhavati. Dhatuhu ityukte kevalaha dhatuhu na bhavati. Padam bhaveche tatra ting pratyayah va krit pratyayah va bhavati. Ataha kridantah va tingantaha va dhatuhu asti tatra ityarthaha. Purva parayoho vruddhihi bhavati. Avarnantad upasargat hrasva rikaradau dhatau pare. Tatra riti ityasti rit yatha at iti hrasva akaraha riti ityatra rikaradau dhatau pare purvaparayoho vruddhihi ekadeshaha bhavati. Ka vruddhihi bhavati? Akaraha raparaha. Tatra kaischit prishtam. Uran raparaha ityatra an iti adeshaha chet tatra savarnagrahanam katham akarasya katham raparatvam iti पूर्वमपि उक्तम उरन रपरः इति विधिसूत्रम नास्ति. अत्र अण् विधीयमानम न. उरन रपरः is not saying अण् will be the adesha. It is just saying if at any place you see the अण् as an adesha. In the context of uran raparah, अण् इति विधीयमानम नास्ति. अतः तत्र सवर्ण ग्रहणस्य न कापि विप्रतिपत्तिः अस्ति. अकारस्य अर् इति भवति, आकारस्य आर् इति भवति. ऋवर्णस्य गुणवृद्धि अरारौ इति महाभाष्ये बहुधा उच्यते. अतः अत्र आर् इति वृद्धिः आदेशः भवति. इदानीम् अत्र कश्चित् प्रश्नः. आत् उपसर्गात् इत्युक्ते अवर्णान्तात् उपसर्गात् इत्यर्थः कृतः. ऋति धातौ इत्यत्र तु ऋकारादौ धातौ इति. एतत् कथं भवति इत्यत्र तदन्त विधिः तदादि विधिः इति व्याकरणशास्त्रे उपयुज्यते. तदन्त विधिः इत्युक्ते सामान्यतः विशेषण विशेष्य भावः. इत्युक्ते किं? समान विभक्तौ द्वयमस्ति, समानाधिकरण्यम्.
उन्नतः वृक्षः तत्र उन्नतः इत्यनेन यः पदार्थः उच्यते वृक्ष शब्देन यः पदार्थः उच्यते उभयं समानं तदेव समानाधिकरण्यम् इत्युच्यते तत्र एकं विशेषणं भवति अपरं विशेष्यं भवति एवं विशेषणविशेष्यभावः यत्र अस्ति तत्र वयं सामान्यतः तदन्तविधिः इति वदामः कः अर्थः आत् उपसर्गात् अत्र आत् इति विशेषणम् उपसर्गात् इति विशेष्यं कः अर्थः अकारान्तात् उपसर्गात् an उपसर्ग ending in akara you have a and upasarga how do you relate the two you say that the akara should be at the end of the upasarga एवमेव अतः अंगस्य इति षष्ठी अतः इत्यपि षष्ठी ऑफ अत् ह्रस्व अकारः अंगम् अंगम् इत्युक्ते किम् इति अग्रे ज्ञायते basically some shabda you can write now you can treat it as some shabda so when a is a visheshana to anga we say hrasva akarantasya angasya अंगस्य अन्ते सः ह्रस्व आकारः भवति उपसर्गस्य अन्ते सः आकारः भवति एः धातोः एः इति इ इत्यस्य षष्ठी यथा हरि इत्यस्य हरेः इति भवति एवं इ इत्यस्य एः एः धातोः इ धातु इत्यस्ति चेत् सः इकारः कुत्र अस्ति धातोः अन्ते इकारान्तस्य धातोः सो अकारान्ताद् उपसर्गात् अकारान्तस्य अंगस्य इकारान्तस्य धातोः इत्यादि उच्यते तदर्थं सूत्रमपि अस्ति येन विधिस्तदन्तस्य इति सूत्रं तेन तदन्तविधिः उच्यते विशेषणं तदन्तस्य संज्ञा स्यात् तस्य अपवादः अस्ति सप्तमी विभक्तौ विशेषण विशेष्य भावः अस्ति चेत् सर्वत्र किं दृष्टं पंचमी षष्ठी इत्यादि दृष्टं यत्र तु सप्तमी विभक्तौ विशेषण विशेष्य भावः अस्ति विशेषणं च अल् अस्ति अल् इत्युक्ते कोऽपि वर्णः अत्र यथा अस्ति तथा कश्चित् वर्णः विशेषणम् अस्ति सप्तमी विभक्तौ विशेषण विशेष्य भावः अस्ति तदा तु तदन्तविधिः न भवति अपि तु तदादिविधिः उदाहरणं यि प्रत्यये पूर्वमेव दृष्टं वान्तो यि प्रत्यये तत्र य इति अल् वर्णः प्रत्यये इति विशेष्यं सप्तमी विभक्तौ अस्ति अतः यकारादौ प्रत्यये इति वदामः न तु यकारान्ते प्रत्यये when you have in saptami and you have that visheshana should come at the beginning not at the end so yakaradau pratyaya evameva echi etyedhatyoho etyedhatyutsu ityatrapi drishtam ejadyoho etyedhatyotsu etyedhatyoho so eti and edhati should start with h ऋति धातौ अत्रापि अस्ति आत् उपसर्गात् इत्युक्ते अवर्णान्तात् उपसर्गात् ऋति धातौ इत्युक्ते ऋकारादौ धातौ अत्र एका परिभाषा अस्ति यस्मिन् विधिः तदादौ अल् ग्रहणे इति परिभाषा तदन्तविधेः अपवादः यस्मिन् विधिः तदेव सप्तमी विभक्तौ यत्र अस्ति तद आदौ इति भवति अल् ग्रहणे the visheshana here should be an al for tadanta vidhi we don't have that restriction anyatrapi bhavati अत्र मया दर्शितानि उदाहरणानि तत्रापि अल् वर्णः एव विशेषणं किन्तु अन्यत्रापि तदन्तविधिः भवति तदादिविधेः तु नियमद्वयं सप्तमी विभक्तौ भवेत् पुनश्च अल् विशेषणं भवेत् सो अत्र उपसर्गादृति धातौ इत्यत्र उभयं द्रष्टुं शक्यते
आत् उपसर्गात् इत्यत्र तदादिविधिः, क्षम्यतां तदन्तविधिः, ऋति धातौ इत्यत्र तदादिविधिः. So putting these we get the meaning avarnanta upasarga rikaradi dhatu. So upa iti akaranta upasargah, richati iti rikaradi dhatuः. तत्र किं भवति, वृद्धिः एकादेशः भवति, उपार्च्छति इति रूपम्, उपऋच्छति उपार्च्छति, अ प्लस ऋ अर् गुणे प्राप्ते तस्य अपवादः वृद्धिः भवति। अकार ऋकारयोः स्थाने आर् इति आदेशः। उपार्च्छति एवं प्रऋच्छति प्रार्च्छति, तत्र ऋकारादि शब्दाः अत्यन्तं न्यूनाः, देयर आर नॉट मेनी। अतएव अयं सन्धिः सामान्यतः वृद्धिसन्धिः इति चेत् इदं सूत्रम् अथवा अस्य उदाहरणं न पठ्यते, किन्तु कानिचन सन्ति यत्र अस्ति तत्र भवति। यथा मया उक्तं, यदा पाणिनीयव्याकरणं पठामः बहु प्रसिद्धाः अपि अंशाः पठ्यन्ते, विशिष्टाः विरलाः अपि अंशाः पठ्यन्ते। उभयोः इच्छा यत्र अस्ति तदा एव पठनीयम्। मम केवलं प्रसिद्धमेव आवश्यकं, विरलं नापेक्षितम् इति वक्तुं न शक्यते। यतोहि पाणिनीयव्याकरणं काम्प्रहेन्सिव्, तदेव बहु विशिष्टः अंशः व्याकरणस्य। तत्र केचित् प्रसिद्धानि उदाहरणानि कानिचित् भवन्ति, अप्रसिद्धानि अपि भवन्ति। सो यद् ज्ञायते उदाहरणं तत्र सूत्रं जानीमः, यत्र उभयं न ज्ञायते सूत्रम् उदाहरणम् उभयं जानीमः इत्येव। ओके, अत्र वस्तुतः समाप्यते। अभ्यासः अस्ति सन्धि योजनम् एवं सन्धि विभजनम् इति। सो प्रश्नानाम् उत्तरं दास्यामि, ततः पूर्वं उद्घोषणम्। अग्रिम शुक्रवासरे सारांशः भवति, अध्यायस्य सारांशः अग्रिम शुक्रवासरे भवति। अस्य अध्यायस्य पृथक् परीक्षा इति नास्ति। Okay, so we are not going to have a test for this chapter. We have covered only two sandhis, guna and vriddhi. Tatra विशिष्टाः अंशाः केचित् ज्ञाताः, उत्सर्ग अपवादादयः, किन्तु इदानीं परीक्षा इति नास्ति। अग्रे अनुवर्तनं कुर्मः। अग्रिम अध्याये अच्सन्धि प्रकरणं समाप्यते। अन्ये इतोपि त्रयः सन्धयः सन्ति, पूर्वरूपं पररूपं सवर्णदीर्घः इति। ततश्च प्रकृतिभावस्य विषये केचित् अंशाः सन्ति, तत्सर्वं पठित्वा ततः परीक्षा भवति। So after the next chapter, which is chapter 5, we will have a midterm exam. Okay, it may be a slightly longer one with descriptive answers, but I have not thought about it fully. Idanimeva vivaranam na prichantu agrima adhyayasya ante. So before that I'll give you enough notice, but we will have one midterm exam at the end of the 5th chapter. There is no test for 4th chapter separately. So we will finish this chapter on Friday. Next week, I am not sure if I'll be able to take a class. There are some personal commitments. So there may be a small break. Pariksha tu nasti, agre sakshat panchamadhyayasya patanam eva arabhyate. Okay. So चिंता मास्तु, डिस्क्रिप्टिव इत्युक्ते टाइप करणीयम् इति नास्ति, विलिख्य तस्य फोटो स्वीकृत्यापि प्रेषयितुम् अर्हन्ति। अतः चिंता मास्तु, यथा सर्वेषाम् आनुकूल्यं भवति तथैव कुर्मः। कदा भवति इति चेत् प्रायः फेब्रुवरी मासस्य अन्ते भवति। So approximately either the end of February or the beginning of March. So we will need another 5 or 6 classes to complete the 5th chapter. After that it will be there. Okay. इदानीम् अहं प्रश्नानाम् उत्तरं दातुं प्रयते। अस्तु।
तदादिविधौ उभयं भवेद् वा सप्तमी विभक्तिः अल् सत्यम् उभयं भवेत्. So al includes all letters. There can be other kinds of visheshanas also which are not al. Okay, tesham vishaye agre yatha sandarbham pashyamah. Tadaदिविधौ तु उभयं भवति. Okay. अस्तु, आदितः आरभ्य ये प्रश्नाः सन्ति. कैश्चित् पृच्छते वार्तिकानाम् उच्चारणे क्लेशः अस्ति इति. तत्र यदा पाठितं तदा सत्यमेव तत्र विशिष्य प्रादुहोढोढ्येषैष्येषु अभ्यासं कुर्मः चेत् भवति. तत्र किं करणीयम्, आदौ पृथक् पृथक् पदानि पठनीयानि. प्रात् ऊह ऊढ ऊढि एष एष्येषु, ऊह ऊढ ऊहोढ एवं क्रमशः कुर्मः चेत् भवति. इच्छति चेत् एकवारं पाठयामि, पुनः अनुवक्तुम् अर्हन्ति. Then you can go ahead and practice. Okay, it's a valid this one because I'm sure even I found it pretty difficult for a long time. Both pravatsatara and praduhodhodhyeshaishyeshu. Uma Devi Bhagini, anuvadati va? Yeah, Bhagini. Ha. Praduhodho dhyeshaishyeshu. Please repeat. Dhyeshai. Yeshai. Dhyeshai. Keshai. Can I see? Yeah. Dhyeshai. I'll see if I have the slide. Just a moment. Because without that I'm finding it difficult. Yeah, I got it. Okay. And I'll also see if I can have it here. Okay. Praduhodho dhyeshai Sheshu. So praduhodho dhyeshaishyeshu. Praduhodhyeshaishyeshu. Thank you, Bhagini. Thank you, Bhagini. Next. Can you read once again? Praduhodhyeshaishyeshu. So anantaram dvitravaram vivaranam pathyate chet, it may be easier. So the next one, pravatsatara. So pravatsatara. Kambala. Vasanarna. Dashanam rune. Pravatsatara. Kambala. Vasanarna. Dashanam rune. Pravatsatara Kambala Vasanarna Dashanam rune. Pravatsatara Kambala Vasanarna Dashanam rune. Samyak. Thank you. Thank you. Okay. So we go back to the questions. So ajadi dhatu means dhatu starting with ach. Satyam. Yatsya dhatoho athava dhatu rupasya adau ach varnah asti saha ajadi dhatuhu.
हाँ, अत्र केनचित् पृष्टम् अत्र अस्मिन्नेव प्रवत्सतर कम्बलवसनारण दशानाम् इत्यत्र षष्ठी किमर्थम् इति कदाचित् व्यत्ययः भवति। इदं वार्तिकम् इत्यतः एतेषां ऋणशब्दे परे वृद्धिः इति प्रसङ्गादेव तत्र एकादेशः इति ज्ञायते। Technically, yes, it should have been very strictly, it should have been Panchami, but the Vartikakara has used Shashti. एचोयवायावः वान्तोयि प्रत्यये इति उत्सर्गः अपवादः भवति वा इति चिन्तनीयम्। उत्सर्गः अपवादः इत्युक्ते किम्? अस्माभिः यद्दर्शितं तथा एकस्य उत्सर्गसूत्रस्य यन्निमित्तं तदेव तेषु अन्तर्भवति चेत् अपवादस्य निमित्तं। So if you look at एचोयवायावः, एचः अचि परे अयादि आदेशः भवति। एचः अथवा ओदौ तोः यकारादौ प्रत्यये परे. So if you look at it, there are actually two separate sets, right? So one is where you have h and ach, the other way is where you have h and a yakara adi pratyaya. They are not within the other. That is the apava, the nimitta for Vanto yi pratyaye is not within the nimittas of echoyavayavaha. So it is not an apavada, it is a separate vidhi. Echoyavayavaha iti vidhihi natu apavadaha. Sorry, Vanto yi pratyaye iti पृथक विधिः स्वतंत्र विधिः न तु एचोयवायावः इत्यस्य अपवादः. Sutra numbers in slide 102 have typos. Yes, so there is only, so it is 56, 57, 58 and 59. Okay. प्रारम्भः इत्यत्र उपसर्गः नास्ति वा इति अस्ति. तत्र प्र आ इति उभयोः तत्र रभ इति धातुः अस्ति, रभराभस्ये इति. अतः क्रियायोगः अस्ति, तत्र तु उपसर्गत्वम् अस्त्येव. कुत्र अन्यानि उदाहरणानि इति चेत् कदाचित् लभ्यते. किं? प्राचार्यः, प्र आचार्यः, तत्र साक्षात् उपसर्गत्वं नास्ति. प्र इत्यस्य आचार्य इत्यस्य, प्र इत्यस्य अर्थः तु प्रगतः इत्युच्यते, किन्तु प्राचार्यः इत्यत्र प्र इत्यस्ति आचार्यः इत्यस्यैव तत्र एतदस्ति. एवम् अन्यत्रापि उदाहरणानि सन्ति प्रादीनां यत्र उपसर्गत्वं नास्ति. तत्र आ इत्यस्य पृथक् पदत्वम् अस्ति वा इति चेत् अस्ति. सो द आ हिमालयात् इत्यत्र आ इति पृथक् पदम् अव्ययं भवति. सो अत्र निपाताः इत्यस्य कः अर्थः इति केनचित् पृष्टम्. सो निपाताः इति कश्चित् अधिकारः अष्टाध्याय्याम् अस्ति. सो इट्स् ए वेरी लाङ्ग् अधिकार. तत्र अव्ययानि इत्युक्ते निपाताः इति विशिष्टा संज्ञा. सो अस्मिन् अधिकारे प्राग्रीश्वरान् निपाताः इति सूत्रम्. अस्मिन् अधिकारे अयं दीर्घः अधिकारः. इतः आरभ्य 1497 प्रायः 40 शब्दाः सन्ति. ते सर्वे निपाताः भवन्ति इत्युच्यते. निपात इस् अ संज्ञा ऑफ व्याकरण. तस्य प्रयोजनानि सन्ति. एकं प्रयोजनं तु अव्ययं भवति. सो ऑल दीस् निपातास् आर् अव्ययास्. सो तत्र उपसर्गाः सन्ति. चादयः, चादी इति कश्चित् गणः अस्ति. अनन्तरं च्वी प्रत्ययान्त शब्दाः, अलम, पुरः, अस्तम, तिरः इत्यादि बहवः शब्दाः सन्ति. येषाम् अव्ययत्वं भवति. निपात संज्ञा अस्ति,
निपातसंज्ञा प्रयुक्तानि भिन्नानि कार्याणि सन्ति अव्ययत्वसम्पादनम् इत्यपि एकं प्रयोजनं भवति निपातसंज्ञायाः। अस्तु। कृदन्तैः सह अपि उपसर्गसंज्ञा भवति वा? भवति। धातुः अस्ति चेत् अलं तिङन्तं वा कृदन्तं वा उभयत्रापि उपसर्गसंज्ञा भवत्येव। अस्तु। सो निपातस्य किं प्रयोजनम् इति बहुभिः पृष्टं। मया उक्तं। सो तत्र अव्ययसंज्ञा इति एकं प्रयोजनम्, अन्यानि अपि प्रयोजनानि सन्ति। तत्र यदा प्रकृतिभावं पठामः तत्रापि ज्ञायते। यत्र उपसर्गसंज्ञा नास्ति तत्र किं नाम इति चेत् प्रादिः इत्येव नाम। So if they are not upasarga, they are just called pradis. So there is just one more question which I'll answer and close. So tadadi vidhi tadanta vidhi iti किंचित पुनः आंग्लभाषया विवरितुं कैश्चित् पृष्टमस्ति. So I'll just explain it briefly in English for those who didn't understand. So wherever there is a Visheshana and Visheshya, normally the Visheshana is related as being at the end of the Visheshya. So if at upasarga is qualified by a, which means that upasarga has a. So where is this a? A is present at the end of upasarga. So akaranta upasarga. Okay, because I mean it's a Visheshana. How does it qualify? So it qualifies by being at the end. So when I say at and anga, so anga is qualified by at, which is hrasva akara. So where is this hrasva akara? At the end of the anga, hrasva akaranta anga. Similarly, if you have e as a qualifier to a dhatu, we say the dhatu has an e at the end. So this is called tadanta vidhi, given by the sutra yena vidhis tadantasya. Whereas as an exception, an apavada to it, if that Visheshana and Visheshya, basically they will both have the same vibhakti. So if they are in Saptami vibhakti and Visheshana is a single letter, Visheshana can be a letter, it can be a word also. We will see that in some cases. Say there are cases where, for example, if something is given for jara, say there is a sutra jaraya jarasanyatarasyam which says the word jara is replaced by jaras. Okay. Now this says if this jara is actually a visheshana to the anga. So it says where the anga ends with jara, which means if I have a word like say nirjara, which is ending in jara, there also the karya will apply. Okay, so the Visheshana need not always be a letter. It can be a word also, because we have samasas, right? So if you have a word, there can be a samasa with this word at the end. So this Tadadi Vidhi has two conditions. One is that it has to be in Saptami Vibhakti, and the second is that Visheshana should be only a single letter and not a word like this. So in such a context, instead of Tadanta, instead of saying it should be at the end of the Visheshya, we say it should be at the beginning of the Visheshya. So when I say Yi Pratyaye, it is not Yakaranta Pratyaye. It is Yakaradi Pratyaye. Ya should be at the beginning of the Pratyaya. Similarly, when I say Riti Dhatau, it is not a Dhatu ending with R. It is a Dhatu beginning with R. Okay. So that is Tadadi Vidhi. It is given by a Paribhasha, an independent rule called Yasmin Vidhis Tadada Valgrahane.
We use it frequently in understanding the sutras. Okay. Visheshana is adjective. Visheshya is qualified. I don't know if there is a technical term in English grammar. So the qualifier and the qualified. It is a noun basically. But using a noun in is bit misleading because in Samskrita, Visheshanas are also nouns. Nouns as in a Namapada. When we say a Subanta, Visheshana is also a Subanta, Visheshya is also a Subanta. So English has that clear distinction, a noun and an adjective. But if we take a noun as a Subanta, in Samskrita both Visheshana and Visheshya are Subantas. So it is always better to use that term itself, Visheshana and Visheshya. Okay. The moment I say a noun, you will ask, is the Visheshana not a noun? So it is, as in, it depends on, now we will have to define what is a noun. So that will depend on the English or Samskrita definition. So there are problems when we use the terms of grammar of different languages, right? So Visheshana and Visheshya. So to understand Visheshana is the adjective, that which qualifies. That which is qualified by the Visheshana is the Visheshya. We'll stop here. Yena akshara samamanayam adhigamya maheshwarat kritsnam vyakaranam proktam tasmai paninaye namaha. Vakyakaram vararuchim bhashyakaram patanjalim paninim sutrakaram cha pranatosmi munitrayam natva saraswatim devim shuddhang gunyam karomyaham paniniya praveshaya laghu siddhanta kaumudim.